श्री गायत्री कवचं 1 याज्ञवल्क्य उवाच स्वामिन् सर्वजगन्नाथ संशयोऽस्ति महान् मम चतुष्षष्टिकलानां च पातकानां च तद्वद मुच्यते केन पुण्येन ब्रह्मरूपं कथं भवेत् देहश्च देवतारूपो मन्त्ररूपो विशेषतः क्रमतः श्रोतुमिच्छामि कवचं विधिपूर्वकं ब्रह्म उवाच अस्य श्रीगायत्री कवचस्य ब्रह्मविष्णुरुद्रा ऋषयः ऋग्यजुस्सामातवार्णि छन्दांसिं परब्रह्मस्वरूपिणी गायत्री देवता भूर्बीजं भुवशक्तिः स्वकीलकं श्रीगायत्री प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः ॐ ब्रह्मविष्णुरुद्र ऋषिभ्यो नमः शिरसि ऋग्यजुः सामाथर्वच्छन्दोभ्यो नमः मुखे परब्रह्मस्वरूपिणी गायत्री देवतायै नमः ह्यदि भूः बीजाय नमः गुह्ये भुवः शक्तये नमः पादयोः स्वः कीलकाय नमः नाभौ विनियोगाय नमः सर्वाङ्गे करन्यासः ॐ भूर्भुवः स्वः तत्सवितुरिति अङ्गुष्ठाभ्यां नमः ॐ भूर्भुवः स्वः वरेण्यमिति तर्जनीभ्यां नमः ॐ भूर्भुवः स्वः भर्गो देवस्येति मध्यमाभ्यां नमः ॐ भूर्भुवः स्वः धीमहि इति अनामिकाभ्यां नमः ॐ भूर्भुवः स्वः धियो यो नः इति कनिष्ठिकाभ्यां नमः ॐ भूर्भुवः स्वः प्रचोदयादिति करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः ॐ भूर्भुवः स्वः तत्सवितुरिति हृदयाय नमः ॐ भूर्भुवः स्वः वरेण्येति शिरसे स्वाहा ॐ भूर्भुवः स्वः भर्गो देवस्येति शिखायै वषट् ॐ भूर्भुवः स्वः धीमहीति कवचाय हुम् ॐ भूर्भुवः स्वः धियो यो नः इति नेत्रत्रयाय वौषट् ॐ भूर्भुवः स्वः प्रचोदयादिति अस्राय फट् प्रार्थना वर्णास्रां कुण्डिकाहस्तां शुद्धनिर्मलज्योतिषीं सर्वतत्त्वमयीं वन्दे गायत्रीं वेदमातरम् अथ ध्यानं मुक्ता विद्रुमहे मनीलधवलच्छायैर्मुखे श्रीक्षणैर्युक्तामिन्दुनिबद्धरतमुकुटां तत्त्वार्थवर्णात्मिकां गायत्रीं वरदा भयाङ्कुशकषां शूलां कपालं गुणं चङ्गं चक्रमतारविन्दयुगलं हस्तैर्वहन्तीं भजे अथ कवचम् ॐ गायत्री पूर्वतः पातु सावित्रे पातु दक्षिणे ब्रह्मविद्या च मे पश्चादुत्तरे मां सरस्वती पावकीं मे दिशं रक्षोत्पावकोज्ज्वलशालिनी यातु दानीं दिशं रक्षे दातु दानगणार्दिनी पवमानीं दिशं रक्षेत् पवमानविलासिनी दिशं रौद्रीमवतु मे रुद्राणि रुद्ररूपिणी ऊर्ध्वं ब्रह्माणि मे रक्षे दधस्तादैष्णवी तथा एवं दशदिशो रक्षेत् सर्वतो भुवनेश्वरी ब्रह्मास्त्रस्मरणादेव वाचां सिद्धिः प्रजायते ब्रह्मदण्डश्च मे पातु सर्वशस्त्रास्त्रभक्षकः ब्रह्मशीर्षतस्था पातु शत्रूणां वधकारकः सप्तव्याह्यतः पान्तु सर्वदा बिन्दुसंयुतः वेदमाता च मां पातु सरहस्या सदैवता देवी सूक्तं सदा पातु सहस्राक्षरदेवता चतुष्षष्टिकला विद्या दिव्याद्या पातु देवता बीजशक्तिश्च मे पातु विक्रमदेवता तत्पदं पातु मे पादौ जङ्गे मे सवितुः पदं वरेण्यं कटिदेशं तु नाभिं तथैव च देवस्य मे तु हृदयं धीमहि इति गलं तथा धियो मे पातु जिह्नायां यः पदं पातु लोचने ललाटे नः पदं पातु मूर्धानं मे प्रचोदयात् तद्वर्णः पातु मूर्धानं सकारः पातु फालकं चक्षुषि मे विकारस्तु श्रोत्रं रक्षेतु कारकः नासापुटे बकारो मे रेकारस्तु कपोलयोः निकारस्त्वदरोष्टे च यकारस्तूर्धौष्टके आस्य मध्ये बकारस्तु गोर्कारस्तु कपोलयोः देकारः कण्ठदेशे च वकारः स्कन्धदेशयोः स्यकारो दक्षिणं हस्तं धीकारो वामहस्तकं मकारो हृदयं रक्षेत् द्विकारो जठरं तथा धिकारो नाभिदेशं तु योकारस्तु कटिद्वयं गुह्यं रक्षतु योकार ऊरु मे नः पदाक्षरं प्रकारो जानुनी रक्षेत् चोकारो जङ्गदेशयोः दकारो गुल्फदेशं तु यात्कारः पादयुग्मकं जातवेदेति गायत्री त्रयम्बकेति दशाक्षरा
सर्वतः सर्वदा पातु आपो ज्योतीति षोडशी इदं तु कवचं दिव्यं बाधाशतविनाशकं तत्तु षष्टिकला विद्या सकलैश्चर्यसिद्धिदं जपारम्भे च हृदयं जपान्ते कवचं पठेत् स्त्रीगोब्राह्मणमित्रादिद्रोहाद्य किल पातकैः मुच्यते सर्वपापेभ्यः परं ब्रह्मादिगच्छति पुष्पाञ्जलिं च गायत्र्या मूलेनैव पठेत् सुखं शतसहस्रवर्षाणां पूजायाः फलमाप्नुयात् भूर्जपत्रे लिखित्वैतत् स्वकण्ठे धारयेद्यदि शिखायां दक्षिणे बाहो कण्ठे वा धारयेद्दुतः त्रैलोक्यं चोपयेत् सर्वं त्रैलोक्यं दहति क्षणात् पुत्रवान् धनवान् श्रीमान् नानाविद्यानिधिर्भवेत् ब्रह्मास्त्रादीनि सर्वाणि तदङ्गस्पर्शनात्ततः भवन्ति तस्य तुल्यानि किमन्यत् कथयामि ते अभिमन्त्रितगायत्री कवचं मानसं पठेत् तज्जलं पिबतो नित्यं पुराश्चर्यफलं भवेत् लघुसामान्यकं मन्त्रं महामन्त्रं तथैव च यो वेत्ति धारणं युञ्जन् जीवन्मुक्तः स उच्यते सप्ताव्याहतयो विप्र सप्तावस्थाः प्रकीर्तिताः सप्तजीवशता नित्यं व्याहति अग्निरूपिणी प्रणवे नित्ययुक्तस्य व्याह्यतीचु स सप्तसु सर्वेषामेव पापानां सङ्करे समुपस्थिते शतं सहस्रमभ्यच्छं गायत्री पावनं महत् दशशतमुष्टोत्तरशतं गायत्री पावनं महत् भक्तिमान्यो भवेद्विपः सन्ध्याकर्म समाचरेत् काले काले तु कर्तव्यं सिद्धिर्भवति नान्यथा प्रणवं पूर्वं रुद्रुत्य भूर्भुवः स्वस्ततैव च तुर्यं सहैव गायत्री जप एव मुदाह्यतम् तुर्यपादमुत्सृज्य गायत्रीं च जपे द्विजः स मूढो नरकं याति कालसूत्रमदो गतिः मन्त्रादौ जननं प्रोक्तं मन्त्रान्ते मृतसूतकम् उभयोर्दोषनिर्मुक्तं गायत्री सफला भवेत् मन्त्रादौ पाशबीजं च मन्त्रान्ते कुशबीजकं मन्त्रमध्ये तु या माया गायत्री सफला भवेत् वाचिकं त्वमेकमेव स्यादुपांशुं शतमुच्यते सहस्रं मानसं प्रोक्तं त्रिविधं जपलक्षणम् अक्षमालां च मुद्रां च गुरोरपि न दर्शयेत् जपं चाच्च नामिकामाद्य पर्वणि अनामामध्यया हीना कन्यष्टादिक्रमेण तु तर्जनीमूलपर्यन्तं गायत्री जपलक्षणं पर्वभिस्तु जपेदेवमन्यत्र नियमः स्मृतः गायत्र्या वेदमूलात्वाद्वेद्वः पर्वसु गीयते दशाभिर्जन्म जनितं शतेनैव पुराकृतं त्रियुगं तु सहस्राणि गायत्री हन्ति किल्बिषं प्रातःकालेषु कर्तव्यं सिद्धिं विप्रो च इच्छति नादालये समाधिश्च सन्ध्यायां समुपासते अंगुल्यग्रेणं यज्ञप्तं मेरुलङ्घने असंज्ञाया च यज्ञप्तं तज्जप्यं निष्फलं भवेत् विना वस्त्रं प्रकुर्वीत गायत्री निष्फला भवेत् वस्त्रपुच्छं न जानाति वृथा तस्य परिश्रमः गायत्रीं तु परित्यज्य अन्यमन्त्रमुपासते सिद्धान्नं च परित्यज्य भिक्षामठिति दुर्मतिः ऋषिश्चन्दो देवताख्या बीजशक्तिश्च कीलकं विनियोगं न जानाति गायत्री निष्फला भवेत् वर्णमुद्रा ध्यानपदमावाह न विसर्जनं दीपं चक्रं न जानाति गायत्री निष्फला भवेत् शक्तिन्यासस्तथा स्थानं मन्त्रसम्बोधनं परं त्रिविधं यो न जानाति गायत्री निष्फला भवेत् पंचोपचारकांश्चैव होमद्रव्यं तथैव च पंचांगं च विना नित्यं गायत्री निष्फला भवेत् मंत्रसिद्धिर्भवेज्जातु विश्वामित्रेण भाषितं व्यासो वाचस्पतिं जीवस्तुता देवी तपः स्मृतौ देवी जप्ता सहस्रं सा ह्युपपातकनाशिनी लक्षजाप्ये तथा तच्च महापातकनाशिनी कोटिजाप्येन राजेन्द्र यदिच्छति तदाप्नुयात् न देयं परिशिष्येभ्यो ह्यभक्तेभ्यो विशेषतः शिष्येभ्यो भक्तियुक्तेभ्यो हन्यता मृत्युमाप्नुयात् इति वशिष्ठसंहितायां श्रीगायत्री कवचम्।